ॐ मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 35 पाठः गतपाठः प्रवृत्तः। 35 पाठस्य अस्य आरम्भे अस्माभिः तावत् तत्र विशेषेण अन्तर इति शब्दविचारः कृतः। तत्र अपुरीति वक्तव्यम् इति वार्तिकं पठितं। नाम अन्तर इति शब्दः यदा पुर् इति शब्दस्य विशेषणत्वेन प्रयुज्यते, अर्थात् पुरर्थे यदा अयम् अन्तर इति शब्दः प्रयुज्यते तदा अस्य सर्वनामसंज्ञा न भवति इति वक्तव्यम्। तेन अन्तरस्यां पुरि इति अनिष्टं रूपं न लभ्यते, अपि तु अन्तरायां पुरि इत्येव रूपं लभ्यते। यतोहि सर्वनाम नाम स्त्रीलिङ्गे सप्तमीविभक्तेः एकवचनादौ तत्र नाम सर्वनाम्नस्याढ्रस्वश्च इत्यनेन स्याडागमः सर्वनामकार्यपरकः भवति। सः अत्र नापेक्षितः, अन्यथा अनिष्टं रूपं भवति। एवमेव अन्यत्रापि, न केवलं सप्तम्यामेव, सप्तम्याः एकवचने एव, परन्तु इतरत्र अन्तरा इति शब्दस्य स्त्रीलिङ्गस्य अन्यत्र रूपेषु अपि सर्वनामसंज्ञायाः निषेधः वक्तव्यः। यत्र तु पुरर्थः नास्ति, नाम पुरः अर्थः नास्ति, तत्र तु सर्वनामसंज्ञा अन्तरा इत्यस्य शब्दस्यापि भवति। समीचीनम्। अन्तरं बहिर्योगोपसंज्ञानयोः इत्यत्र अन्तरशब्दस्य अन्ये च अर्थाः ये सन्ति तेषाम् अर्थानाम् अपि विषये अस्माभिः स्पष्टता प्राप्स्यते। ततश्च तत्र सूत्रम् अस्माभिः अग्रिमम् आरब्धं। तत्र पूर्वपरावरदक्षिणोत्तरावराधराणि व्यवस्थायाम संज्ञायाम् इति। तस्मिन् सूत्रे अस्माभिः पदच्छेदः पदपरिचयः प्राप्तः। तस्य च नाम तत्र समस्तपदे कथं विग्रहः भवति, कः समासः वर्तते इत्यादिकं सर्वम् अस्माभिः दृष्टम्। तत्र पूर्वपरावरदक्षिणोत्तरावराधराणि व्यवस्थायाम संज्ञायाम् आहत्य सप्तशब्दाः अत्र पठिताः भवन्ति। पूर्वादयः तेषां व्यवस्थायां गम्यमानायाम् अथवा व्यवस्थार्थे गम्यमाने असंज्ञायां नाम संज्ञाभूताः इति शब्दाः न भवन्ति, तदा एतेषां सर्वनामसंज्ञा जसि परतः विकल्पेन भवति। नाम जस् इति प्रत्ययः यदा परतः भवति तदा विकल्पेन भवति। अपि च अस्मिन्नेव क्रमे अस्माभिः तत्र दृष्टं यत् अमीषां जसि परतः विकल्पेन सर्वनामसंज्ञार्थम् अष्टाध्याय्यां पूर्वावरदक्षिणोत्तरावराधराणि व्यवस्थायाम संज्ञायाम् इत्यस्य सूत्रस्य प्रयोजनम् अस्ति। अपि च एतद्भिन्नस्थलेषु नाम जस् इति स्थलं विहाय अन्याः याः
विंशतिः विभक्तयः वर्तन्ते। तासु परतः तु एतेषां सप्तशब्दानां नित्यतया एव सर्वनामसंज्ञा भवति इति गणपाठे इदं सूत्रं यत् पठितं वर्तते तस्यापि एकं भिन्नं प्रयोजनम्, अष्टाध्याय्याम् इदं यत् सूत्रं पठितं वर्तते तस्यापि एकं भिन्नं प्रयोजनम् अस्माभिः स्फुटीकृतम्। अपि च अस्य सूत्रस्य द्विः पाठः वर्तते, अतः अत्र द्विरुक्तिदोषः वर्तते इति अस्याः शङ्कायाः अपि अस्माभिः निरासः, निवारणं वा कृतम्। सामान्येन उदाहरणं पूर्वे पूर्वाः इति दृष्टं, परन्तु तत्र यः अर्थः सूत्रस्य कृते अपेक्षितः अस्ति, कः अर्थः? व्यवस्था इति अर्थः। तस्य व्यवस्था इत्यस्य अर्थः कः? व्यवस्थार्थः इति सत्यं, परन्तु व्यवस्था नाम का, कथं ज्ञायेत एषा व्यवस्था का अस्ति? यतः व्यवस्था यदा ज्ञाता भवति ततः परमेव वयं प्रयोगं कर्तुमपि समर्थाः भवामः। एषा व्यवस्था अस्ति। अपि च अस्य एतादृशव्यवस्थार्थे गम्यमाने अस्माभिः अयं प्रयोगः अत्र एवं रीत्या कर्तव्यः वर्तते। तदेव व्यवस्था इत्यस्य शब्दस्य एव अर्थः तत्र विग्रहप्रदर्शनपूर्वकं व्याख्यात्रा उच्यमानः वर्तते। मूले तु उक्तं स्वाभिधेयापेक्षावधिनियमो व्यवस्था इति। तत्र विग्रहकरणवेलायां व्याख्यात्रा इत्थम् उक्तं, यदुक्तं तदेव च अस्माकं गतपाठस्य अन्ते विद्यमानाः व्याख्यायाः पङ्क्तयः आसन्। किमुक्तम्? अपेक्ष्यत इत्यपेक्षः, अपेक्ष्यते इति अपेक्षः, कर्मणि घञ् तत्र प्रत्ययो भवति। ततः स्वस्य पूर्वादिशब्दस्य, स्वशब्देन अत्र पूर्वादयः शब्दाः ग्राह्याः, अभिधेयम् अर्थात् वाच्यं, तेन अपेक्षस्य अर्थात् अपेक्ष्यमाणस्य अवधेः इत्युच्यते। अवधेः इत्यतः आरभ्य तु अद्य अस्माभिः पठनीयं वर्तते। मध्ये विग्रहं वयं स्मः, अतः तत् पठनीयं वर्तते। एवं खलु? अतः तत्र अजन्तपुल्लिङ्गप्रकरणस्य अस्माकं क्रमे अधुना 36 पाठः आरब्धः भवति। 36 पाठे अस्मिन् तदेव व्यवस्था नाम का इत्यस्य विग्रहं पुनः संस्मृत्य अस्माभिः अग्रे प्रवर्तनीयं वर्तते। पुनः उच्यते स्वस्य अर्थात् पूर्वादिशब्दस्य, पूर्वादयः ये वर्तन्ते, अभिधेयम् अर्थात् वाच्यम् इति। प्रकृते अभिधेयः अपि वक्तुं शक्यः, स च दिग्देशकालरूपार्थः भवति। तेन अपेक्षस्य, तेन नाम केन? स्वाभिधेयेन अपेक्षस्य अर्थात् अपेक्ष्यमाणस्य। कस्य अपेक्ष्यमाणस्य नाम अपेक्षमाणः कः? अर्थात् स्वाभिधेयापेक्षः कः इत्येतत् स्वाभिधेयापेक्षः अवधिः। एवं खलु? स्वाभिधेयापेक्षः अवधिः। अवधिः अत्र नियमः इत्युच्यते। अवधेः नाम अवधेः नियमः, अवधिः नियमः इति न, अवधेः यः नियमः, एवं खलु? सः नियमः व्यवस्था इत्युच्यते। तद् व्याख्याता कथयन् अस्ति, अवधेः नियमः व्यवस्थाशब्देन विवक्षित इत्यर्थः। व्यवस्था इत्यनेन शब्देन
तत्र विवक्ष्यते इति। समीचीनम्। ततः अग्रे कथयति, ततश्च नियमेन अवधिसापेक्षार्थे वर्तमानानां पूर्वादिशब्दानां जसि सर्वनामसंज्ञा विकल्पः इति फलति। नियमेन अवधिसापेक्षार्थे एवं खलु। अस्य इतोपि सरलतया अर्थः अस्माभिः श्रोतव्यः, ज्ञातव्यः च। उदाहरणत्वेन अपि उदाहरणं स्वीकृतमेव अस्ति, पूर्वे पूर्वाः, तथापि अवधिः कः, कीदृशी च अपेक्षा इति वयं वाक्यपूर्वकम् एकम् उदाहरणं स्वीकृत्य अवगमिष्यामः। अत्रैव अस्य विषयस्य स्पष्टता कर्तव्या। नाम एते पूर्वादयः शब्दाः खलु वर्तन्ते। एते पूर्वादयः शब्दाः यदा स्व अर्थवशात् कस्यचित् अवधेः नियमस्य अपेक्षां यदा कुर्वन्ति, तत्र तादृशी अपेक्षा अथवा तस्याः अपेक्षायाः या स्थितिः सा व्यवस्था इत्युच्यते। यथा पूर्वमुक्तं पूर्वे पूर्वाः इति। तत्र यथा एकम् उदाहरणं स्वीकुर्मः। बङ्गप्रदेशाः पूर्वे अथवा पूर्वाः, तर्हि तत्र जिज्ञासा जायते अथवा प्रश्नः उत्पद्यते, कुतः एते कुतः पूर्वे अथवा पूर्वाः वर्तन्ते। तदा वयं वदामः सौराष्ट्रदेशात्। यथा सौराष्ट्रदेशः भारतस्य वयं यदि मानचित्रं पश्यामः, सौराष्ट्रदेशः क्व वर्तते, पश्चिमस्यां दिशि वर्तते, एवं खलु। बङ्गप्रदेशः क्व वर्तते, बङ्गदेशः एकः तत्र नाम स्थानविशेषः, क्षेत्रविशेषः, तत्रापि भिन्नाः भिन्नाः अन्तः प्रदेशाः भवितुम् अर्हन्ति। यद्यपि अद्यतनव्यवहारे तु समग्रः देशः नाम भारतं, तस्य एकः प्रदेशः बङ्गः इति। परन्तु देशशब्दः अनेकार्थवाचकः। भवन्तः सद्यः बङ्ग इति एकं देशमेव चिन्तयन्तु, सः देशः तत्र मण्डलत्वेन, जिल्लात्वेन, आधुनिकभाषायां जिला इति वदन्ति खलु, मण्डलत्वेन ये विभक्ताः वर्तन्ते ते प्रदेशाः सन्ति इति चिन्तयन्तु। तर्हि ते बङ्गप्रदेशाः पूर्वे सन्ति अथवा पूर्वाः वर्तन्ते इति चेत् कुतः इति चेत् सौराष्ट्रात् अथवा गुजरातदेशात्। अतः प्रकृते पश्यन्तु, नाम एते प्रदेशाः पूर्वे अथवा पूर्वाः वर्तन्ते, कुतः इति यदा विवक्षा जायते, नाम नाम तत्र सौराष्ट्रात् नाम सौराष्ट्रप्रदेशात् इति। तत्र समग्रस्य भारतस्यापि पूर्वदिक् सा एव भवति। अत्र उत्कलराज्यम्, अपि च बङ्गराज्यम् इत्यादीनि राज्यानि अत्र वर्तन्ते। अतः तत्र बङ्गदेशाः पूर्वाः वर्तन्ते इति यदा वाक्यं वयं कथयामः, तदा वाक्यस्य कथनानन्तरम् अथवा श्रवणानन्तरं तत्र कस्यचित् अवधेः अपेक्षा जायते, नाम कस्यचन प्रश्नस्य अपेक्षा जायते अथवा अवधिविशेषस्य अपेक्षा जायते।
सः का अवधिः इति चेत् कुतः पूर्वाः अथवा कुतः पूर्वे इति। तदा वयम् उत्तरं दद्मः अथवा कथयामः आम् तत्र सौराष्ट्रदेशात् एते पूर्वे अथवा पूर्वाः वर्तन्ते। प्रकृते पूर्वशब्दः यः प्रयुक्तः वर्तते खलु सः पूर्वशब्दः तस्य यः अर्थविशेषः वर्तते नाम दिगर्थविशेषः दिगर्थेन स्थानविशेषः यः अवगम्यमानः वर्तते सः पूर्वशब्दस्य यः अर्थः वर्तते सः कस्यचित् अवधेः नियमस्य आकाङ्क्षां भजते। कस्मात् यस्मात् स एव तत्र अवधिः एवं किल। अतः तत्र एतादृश उदाहरणैः अस्माभिः व्यवस्था ज्ञातव्या भवति। नाम एतादृश अवधेः नियमस्य अपेक्षा नाम नियम अवधिः नाम तदेव कस्मात् इदं पूर्वत्वं भजते इति। तादृश अवधेः नियमस्य आकाङ्क्षा यत्र भवति सा व्यवस्था इत्युच्यते इति। इतोपि सरलभाषया यदि कथयामि नाम एते पूर्वे वर्तन्ते अथवा पूर्वाः वर्तन्ते विकल्पेन खलु सर्वनामसंज्ञा भवति जसि परतः। तर्हि यत्र एवं रीत्या उच्चारिते सत्येव अथवा पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्था पराधराणि एतावत् पर्यन्तम् एते ये शब्दाः वर्तन्ते एते यदा प्रयुज्यन्ते तदा अनुक्षणं यदा एतादृशः प्रश्नः यत्र उदेति कः पूर्वे वर्तन्ते अथवा पूर्वाः वर्तन्ते कस्मात् कुतः कस्मात् एतेषां पूर्वत्वं वर्तते कस्मात् एते पूर्वदिशि वर्तन्ते इति एवं खलु तदा एतादृशसन्दर्भः यत्र उपस्थितः भवति सा व्यवस्था इत्युच्यते। तत्र यदि वयं ग्रन्थान्तराणि पश्यामः तर्हि अस्याः व्यवस्थायाः नाम उद्ग्रन्थान् महाभाष्यादीन् शेखरादीन् च ग्रन्थान् यदि पश्यामः तर्हि अस्याः एव व्यवस्थायाः तत्र अन्येपि प्रकाराः लभ्यन्ते नाम भेदाः अत्र वर्तन्ते। तत्र अस्याः व्यवस्थायाः त्रयः प्रकाराः भवन्ति दिग्देशकालरूपाः एवं खलु। तर्हि तत्र नाम दिगर्थे व्यवस्था देशार्थे व्यवस्था कालार्थे च व्यवस्था एवं रीत्या व्यवस्था भेदः भवति इति। तत्रापि भिन्नानि भिन्नानि उदाहरणानि सम्भवन्ति यथा मया अधुना उदाहरणं भवतां पुरतः उपस्थापितं तद् देशवाचकव्यवस्था वर्तते अथवा देशार्थे व्यवस्था सा वर्तते। एवं दिगर्थे अपि व्यवस्था भवति यथा उत्तरस्यां ध्रुवः इत्युच्यते ध्रुवः वर्तते क्व वर्तते उत्तरस्यां दिशि वर्तते एवं खलु। तर्हि तत्र नाम तस्याः दिशः नाम तस्याः दिग्विशेषस्य अत्र परिज्ञानं वयं कुतः कुर्मः नाम यस्यां दिशि ध्रुवः वर्तते ध्रुवाख्यं नक्षत्रं यस्यां दिशि वर्तते सा दिक् उत्तरा दिक् भवति इति कथयामः एवं खलु। नाम तत्र उत्तरस्याः दिशः निश्चयार्थं नाम एषा उत्तरा वर्तते इति निश्चयार्थम् अस्माभिः अवधिभूतः ध्रुवः तत्र स्वीक्रियते एवं खलु। अतः प्रकृतेपि अवधिविशेषस्य नियमस्य आकाङ्क्षा जायते इति कृत्वा अत्रापि व्यवस्था वर्तते इति। एवं
कत्वमपि व्यवस्थायां भवति। यथा पूर्वे युधिष्ठिरादयो राजानः इति यद्यपि अत्र अस्यां टीकायां नास्ति, अन्यैः टीकाकारैः एतादृशानि उदाहरणानि सरलतया अवगमनाय उक्तानि वर्तन्ते, अतः तानि अपि द्रष्टुं शक्यन्ते। नाम पूर्वस्मिन् काले तर्हि पूर्वे युधिष्ठिरादयः राजानः, तर्हि तत्र जिज्ञासा जायते, ते पूर्वे आसन् अथवा पूर्वाः आसन्, परन्तु केभ्यः इति चेत् उत्तरे तत्र उच्यते चन्द्रगुप्तादिभ्यः। चन्द्रगुप्तादिभ्यः तेषां पूर्वत्वम् आसीत्, अतः एतादृश अवधेः आकाङ्क्षा यत्र जायते तत्रापि व्यवस्था इत्युच्यते। एतादृशव्यवस्थायां गम्यमानायामेव च तत्र एतेषां पूर्वपरापर इत्यादिसप्तानां सर्वनामसंज्ञा भवति नान्यथा इति कश्चन नियमः तत्र क्रियते। अपि च संज्ञात्वं तत्र न भवेत् इत्यपि एकः समयः वर्तते। नाम असंज्ञायामेव एषा व्यवस्था, संज्ञायां तु न। एवं किल? अतः इति अत्र उदाहरणेन, नाम वाक्यानि यानि उदाहरणपरतया अस्माभिः स्वीकृतानि तेषां सरलतया अवगमनेन अस्माभिः व्यवस्था बुद्धौ स्थापयितुं शक्या। अधुना भवन्तः विग्रहं यदि पुनः पश्यन्ति अथवा प्रकृते व्याख्यात्रा ततश्च इत्यतः आरभ्य यदुक्तं किं ततश्च नियमेन अवधिसापेक्षार्थे वर्तमानानां पूर्वादिशब्दानां जसि विकल्पसंज्ञा विकल्पः इति फलति। नाम एतादृशी व्यवस्था यत्र जायमाना भवति, स्वाभिधेयापेक्षावधिनियमः, नाम स्वस्य अभिधेयः यः अर्थः वर्तते तस्यः तेन अर्थेन अपेक्षितस्य अथवा अपेक्षस्य अथवा अपेक्षमाणस्य अवधिविशेषस्य यः नियमः नाम तत्र अवधारणं यद् वर्तते सः तादृशः नियमः एव व्यवस्था। तच्च अवधारणम् अथवा सः नियमः कीदृशः इति चेत् आम्, पूर्वे देशाः एते अथवा पूर्वाः देशाः एते इति उक्ते सति यत्र एतादृशी आकाङ्क्षा उत्तिष्ठति, आम् कस्मात् पूर्वे, आम् सौराष्ट्रदेशात् पूर्वे वा अथवा वृन्दावनात् पूर्वे वा, वृन्दावनात् पूर्वा मथुरा वा, वृन्दावनात् पूर्वा अयोध्या वा, अथवा तत्र अमुकात् नगरात् अमुकं नगरं पूर्वं वा इति एतादृशं यदा जिज्ञासानन्तरं यदा वयम् एवम् उत्तरमपि दद्मः, आम् अस्मात् पूर्वत्वम् अस्य वर्तते अथवा एते देशाः सौराष्ट्रदेशात् पूर्वे वर्तन्ते, पूर्वाः वर्तन्ते, अर्थात् पूर्वस्यां दिशि अथवा पूर्वस्मिन् क्षेत्रे वर्तन्ते। एतादृश अवधेः आकाङ्क्षायाः यत्र उपस्थितिः भवति सा व्यवस्था भवति। अपि च तस्यां व्यवस्थायां गम्यमानायाम् एव एतेषां पूर्वासप्तानां तत्र तन्नाम सर्वनामसंज्ञा जसि परतः विकल्पेन भवति इति अपि अस्माभिः तत्र ज्ञातव्यम्। समीचीनम्। अत्र चिन्तनम् अपेक्षितं। कदाचित् व्यवस्थाविषये पुनः पुनः चिन्तनं कृत्वैव अस्माकं स्पष्टीकरणं भवितुम् अर्हेत् इत्यपि अस्माभिः अवधानं कर्तव्यं। परन्तु अत्रैव यदि अयं विषयः स्पष्टीक्रियेत तर्हि अग्रे विषयाणाम् अवगमने क्लेशो न स्यात्। सम्यक्। प्रकृते अन्यानि अपि उदाहरणानि अस्माभिः द्रष्टव्यानि। अत्र तु एकमेव उदाहरणं दत्तं, पूर्वे पूर्वाः। अन्यान् शब्दान् पश्यन्तु। सूत्रे द्वितीयः शब्दः वर्तते पर। तर्हि परे पराः, नाम जसि परतः विकल्पेन सर्वनामसंज्ञा परे पराः। तदनन्तरम् अवर इति वर्तते, अवरे अवराः। दक्षिणे दक्षिणाः। उत्तरे उत्तराः। तदनन्तरम् अपरे अपराः। अधरे अधराः।
एवं रीत्या अत्र जसि परतः सर्वत्रापि व्यवस्थायां गम्यमानायामेव विकल्पेन सर्वनामसंज्ञा वक्तव्या। सर्वनामसंज्ञा एव यदि विकल्पेन तर्हि प्रकृते सर्वनामकार्यमपि विकल्पेन प्रवर्त्स्यति। सर्वनामकार्यस्य अपि यदि विकल्पः तर्हि स्वाभाव्येन अत्र रूपद्वयं लप्स्यते एव। पूर्वे पूर्वाः इत्यादीनि तत्र सर्वत्रापि रूपाणि भविष्यन्ति, सर्वत्रापि रूपद्वयं भविष्यति। ततः प्रत्युदाहरणम् इदानीं ग्रन्थकारेण अस्ति तत्र प्रस्तूयमानम्। किं कथयति इति चेत् तत् पश्यामः। तत्र व्यवस्थायां किमिति इति पृच्छति। नाम व्यवस्थायाम् इति कुतः उच्यते? कुतः उच्यते नाम स्पष्टो अस्ति विषयः। कः विषयः इति चेत् व्यवस्थायाम् इति नोच्येत तर्हि यत्र व्यवस्था नास्ति तत्रापि जसि परतः विकल्पेन सर्वनामसंज्ञा स्यात् अनिष्टानि रूपाणि च लभ्येरन्। अनिष्टानि रूपाणि यथा न लभ्येरन् तदर्थम् असंज्ञायां तदर्थं व्यवस्थायाम् इति वक्तव्यम्। सम्यक्। इदानीं तत्र प्रत्युदाहरणं प्रस्तौति। किं तद् व्याख्याता तत्र प्रश्नस्य स्व अभिप्रायं प्रकटयन् अस्ति, कथयन् च अस्ति। पूर्वादिशब्दानां नियमेन अवधिसापेक्षे एव अर्थे विद्यमानत्वादिति प्रश्नः इति। पूर्वादिशब्दाः ये वर्तन्ते तेषां नियमेन नाम नियमपूर्वकतया, नियमः कः सः अस्माभिः उक्तः एव। नाम यत्र अवधेः सा तत्र नाम पूर्वादिशब्दाः ये वर्तन्ते तैः अपेक्षमाणस्य अवधेः नियमः अस्मात् एते पूर्वाः इति एतादृशः नियमः अवधारणं निर्धारणं वा यत्र जायमानं भवति सा व्यवस्था इत्युच्यते। तर्हि पूर्वादिशब्दानां प्रकृते पङ्क्तिं पश्यन्तु। पूर्वादिशब्दानां नियमेन अवधिसापेक्षे एव अर्थे विद्यमानत्वादिति प्रश्नः। नाम तादृश अवधिसापेक्षे अर्थे एव गम्यमाने तेषां विकल्पेन जसि परतः सर्वनामसंज्ञा भवति इति खलु उक्तम्। तत् कुतः? नाम व्यवस्थायाम् इति यः निर्बन्धः कृतः सः निर्बन्धः कुतः? तत्र उदाह्रियते न प्रत्युदाह्रियते। किं दक्षिणाः गाथकाः इति कथयति। अत्र दक्षिणशब्दः नावधि अपेक्ष इति भावः इति। प्रकृते दक्षिणशब्दस्य कः अर्थः? कुशलः अथवा चतुरः, एतादृशाः अर्थाः भवन्ति। तर्हि अत्र उच्यमानं वर्तते नाम अत्र दक्षिणशब्दः न अवध्यपेक्षः इति भावः। नाम एते गाथकाः ये वर्तन्ते ते दक्षिणाः वर्तन्ते। न अग्रे तस्य अर्थः अपि उक्तः मूले कुशलाः वर्तन्ते इति। कुशलाः इत्यर्थः इति मूले उक्तं खलु। अतः अर्थात् अस्य अर्थः कः? कुशलाः वर्तन्ते इति। तर्हि प्रकृते यथा व्यवस्था अस्माभिः पूर्वं दृष्टा तथा अत्र न वर्तते। कथयति अग्रे। पार्श्ववर्तिनः गाथकाः नाम दक्षिणभागे ये वर्तन्ते गाथकाः इत्यत्र कस्मात् इत्यपेक्षा अस्त्येवेति इति इत्यत आह कुशलाः इत्यर्थः। नाम एते गाथकाः सम्यक्। भवन्तः तत्र गाथक इति शब्दस्य अर्थं तु जानीयुः एव। तत्र
नाम गायकः, गायकविशेषः गाथकः इत्युच्यते। यः गानं करोति सः गाथकः इत्युच्यते। वेदमन्त्राणामपि गानं क्रियते खलु, सामवेदे विद्यमानानां। सः गाथकः भवति इति। तर्हि अत्र व्याख्याता किं कथयन्नस्ति नाम दक्षिणपार्श्ववर्तिनः गाथकाः नाम भागद्वयं वर्तते, उत्तरभागः दक्षिणभागश्च। तत्र दक्षिणपार्श्वे अथवा पार्श्वद्वयम् अस्ति इति चिन्तयन्तु। दक्षिणपार्श्वे ये गाथकाः वर्तन्ते इति यदि कथयामः, नाम एतादृशम् अर्थं यदि अत्र दक्षिणशब्दस्य स्वीकुर्मः, तर्हि कथयति इत्यत्र कस्मादित्यवध्यपेक्षया, नाम तर्हि एते उत्तरपार्श्वे वर्तन्ते गाथकाः, ते कस्मात् कस्मात् तत्र दक्षिणाः वर्तन्ते अथवा दक्षिणे वर्तन्ते इति एतादृश अवध्यपेक्षा अत्र भवत्येव खलु। वाक्यं श्रुत्वा ज्ञायते एव किल। तथा चेत् तत्र व्यवस्था अपि भविष्यति। व्यवस्था यदि भविष्यति तर्हि तु अत्र सर्वनामसंज्ञा स्यात्। विकल्पेन दक्षिणे गाथकाः इत्यपि रूपं स्यात् इति चेत् तथा न। अत्र दक्षिणपार्श्ववर्तिनः इति अर्थो नास्ति। अत्र तु भिन्नः अर्थः अस्ति। कः? कुशलाः इत्यर्थ इति। प्रकृते तु कुशलार्थो वर्तते। दक्षिणशब्दः कुशलार्थे स्वीकृतः वर्तते, न तु दिग्विशेषः अयम् अर्थः वर्तते। तर्हि कुशलार्थः यदि स्वीक्रियते, नाम एते गाथकाः नाम एते गायकाः ये वर्तन्ते ते कुशलाः वर्तन्ते इति यदि अर्थं वयं स्वीकुर्मः, तर्हि तत्र कथयति, तदेव कथयति, यद्यपि प्रावीण्यमपि कस्मात् इत्यवध्यपेक्षमेव। नाम कुशलाः अर्थात् कोऽर्थः? प्रवीणाः इत्यर्थः। तर्हि केषाम् अपेक्षया एते प्रवीणाः इत्याद्यवध्यपेक्षा तत्रापि सम्भवत्येव खलु, वा न वा? अतः अत्रापि व्यवस्था अस्ति एव। कथयति तथापि उत्तरे प्रत्युत्तरे च शक्तः इत्यादि प्रत्युदाहरणं बोध्यम् इत्याहुः। न उत्तरे प्रत्युत्तरे च शक्तः इति प्रत्युदाहरणं बोध्यम्। न उत्तरे प्रत्युत्तरे च शक्तः। नाम अयं गाथकः एवं रीत्या नाम शक्तः नाम समर्थः वर्तते एवं खलु। उत्तरे प्रत्युत्तर नाम उत्तरदाने प्रत्युत्तरदाने च शक्तः नाम शक्नोति इत्यादिकं भिन्नम् अत्र प्रत्युदाहरणं बोध्यम्। उत्तरे नाम उत्तरदाने एषः शक्तः वर्तते, प्रत्युत्तरदाने एषः शक्तः वर्तते उत्तरे, तर्हि तत्र उत्तर इति शब्दः वर्तते एवं खलु। नाम अत्र तर्हि यदि नाम अत्र अभिप्रायः कः अस्ति व्याख्यातुः, यदि भवन्तः एतदुदाहरणं स्वीकर्तुं नेच्छन्ति, दक्षिणाः गाथकाः, तत्रापि व्यवस्था कथञ्चित् भवितुमेव अर्हति इति, अतः विकल्पेन सर्वनामसंज्ञा स्यात्, तर्हि तस्य कृते उच्यमानं वर्तते भिन्नं। तर्हि तत्र उदाहरणं स्वीकरोतु। किम्? उत्तरे प्रत्युत्तरे च शक्तः, परन्तु उत्तरे प्रत्युत्तरे शक्तः इति कथमुदाहरणं शक्यते? उत्तरे प्रत्युत्तरे इति यदि सप्तमी स्वीक्रियमाणा स्यात्, तर्हि नाम व्याख्यातुः पङ्क्तेः अत्र चिन्तनं क्रियते तावदेव। उत्तरे प्रत्युत्तरे इति यदि सप्तमी स्वीक्रियमाणा स्यात्, तर्हि तु सः सप्तम्याः विषयः खलु गतः, वा न वा? व्यवस्थायाम् असंज्ञायाम् इत्यनेन तु जसि परतः खलु सर्वनामसंज्ञा उच्यमाना वर्तते इत्यपि एकः अत्र चिन्तनाय विषयः उपस्थितः। जसि परतः व्यवस्थायां गम्यमानायां सर्वनामसंज्ञा भवति। तर्हि तदेव नाम अस्तु, जसि सर्वनामसंज्ञा भवति यदि,
तर्हि जसं विहाय अन्यत्र अन्याः याः विभक्तयः वर्तन्ते तत्रापि सर्वनामसंज्ञा तत्र तु सर्वनामसंज्ञा नित्यतया भवति खलु, एतदर्थं सूत्रद्वयमस्ति इत्युक्तं खलु, सत्यम् उक्तं। परन्तु गणसूत्रे यदि पाठः कृतः शब्दानाम् अत्र, तर्हि गणसूत्रे अपि तत्र व्यवस्थार्थः तु अपेक्षितः। गणसूत्रार्थम् अपि व्यवस्थार्थः अपेक्षितः। कुतः? यतोहि गणसूत्रे गणे अपि इदं सूत्रम् अर्थसहितमेव पठितं वर्तते। कथं? तदेव पूर्वपरापरदक्षिणोत्तरापराधराणि व्यवस्थायामसंज्ञायाम् इत्युच्यते खलु। तर्हि उत्तरे प्रत्युत्तरे च शक्तः, तर्हि अत्र सर्वनामसंज्ञा न भविष्यति। कुतः? अत्र व्यवस्था नास्ति। नाम अयम् उत्तरे प्रत्युत्तरे च शक्तः वर्तते, समर्थः वर्तते। परन्तु यथा नाम मूले प्रदत्ते उदाहरणविप्रतिपत्तिः व्याख्यात्रा प्रकटिता, तस्य समाधानं तस्य विप्रतिपत्तिं प्रकटय्य यदुक्तं किम्, यद्यपि प्रावीण्यम् अपि कस्मात् इति अवध्यपेक्षमेव, तर्हि तादृशं किम् अत्र वक्तुं न शक्नुमः वा? उत्तरे प्रत्युत्तरे च शक्तः, तर्हि उत्तरे प्रत्युत्तरे अयं शक्तः कस्मात् शक्तः, नाम कस्य अपेक्षया एषः शक्तः वर्तते। एतादृशी व्यवस्था किम् अत्र न स्याद् वा? न स्यात् कदाचित्। अत एव विचिन्त्य ग्रन्थकारैः इदम् उदाहरणं भवतु इत्युच्यते। अत एव तत्त्वबोधिनीकारः अपि कथयन्नस्ति किम्, तदेव इह अमुकस्मात् कुशलाः इति अवधि अन्वयसम्भवे अपि तन्नियमो नास्ति इति भावः। अग्रे कथ्यते एवम् अधरे ताम्बूलरागः उत्तरे प्रत्युत्तरे शक्तः इत्यपि उदाहर्तव्यम् इति। उत्तरे प्रत्युत्तरे च शक्तः इति, परन्तु तेन दक्षिणाः घातकाः इति एतस्य निरासः अथवा खण्डनं तु तत्त्वबोधिनीकारेण न कृतम् इत्येव प्रतिभाति सद्यः। अस्तु, तर्हि प्रकृते मूले यद् उदाहरणं दत्तं वर्तते अस्माभिः तु तस्य एव समन्वयनाय अत्र प्रयत्नः कर्तव्यः वर्तते। नाम तावदेव यत् प्रकृते उत्तरदाने क्षन्तव्यः, नाम दक्षिणाः घातकाः इत्यत्र दक्षिणपार्श्ववर्तिनः उत्तरपार्श्ववर्तिनामपेक्षया नाम एते दक्षिणवर्तिनः वर्तन्ते इति चेत् केभ्यः इति चेत् उत्तरपार्श्ववर्तिभ्यः एते दक्षिणपार्श्ववर्तिनः वर्तन्ते एते घातकाः इति एतादृशः प्रकृते व्यवस्थार्थः गम्यमानः नास्ति। प्रकृते तु कुशलाः नाम दक्षिणाः अर्थात् कोऽर्थः कुशलाः इत्येव अर्थः अत्र उच्यमानः वर्तते। अपि च एते केभ्यः केषामपेक्षया कुशलाः वर्तन्ते इति न विवक्ष्यते इति अहं चिन्तयामि। यदि अस्यैव उदाहरणस्य सङ्गतिः अत्र कर्तव्या इति न विवक्ष्यते। ते केषामपेक्षया कुशलाः वर्तन्ते इति अवधेयः अपेक्षा एव न क्रियते। ते कुशलाः सन्ति, ते केषाम् अपेक्षया कुशलाः वर्तन्ते अथवा न वर्तन्ते इति निर्णयः नास्ति अत्र। ते स्वकीये कर्मणि कुशलाः वर्तन्ते तावदेव सामान्येन तत्र उच्यते। तदा तु अत्र व्यवस्था नास्ति इति कृत्वा व्यवस्थायाः अभावे अत्र अनयोः द्वयोः नाम एतेषां शब्दानां सर्वनामसंज्ञा अपि न भवति इति बोध्यम्। समीचीनम् इति अस्ति कश्चन विशेषः अत्र। उत्तरे प्रत्युत्तरे च शक्तः नाम उत्तरदाने प्रत्युत्तरदाने वा अथवा उत्तरे प्रत्युत्तरे वा समर्थः वर्तते इति तु अस्य तु उदाहरणस्य सर्वथा निर्दुष्टत्वमेव, प्रत्युदाहरणस्य तु सर्वथा निर्दुष्टत्वमेव दृश्यते व्याख्यायाम्।
नाम एतादृशं प्रत्युदाहरणं तत्र बोध्यम् इति आहुः इति कथयन्ति के प्रायः उद्ग्रन्थस्य रचयितारः अथवा उद्ग्रन्थे ये कृतवन्तः सन्ति चिन्तनं ते जनाः। अस्तु, अस्माभिः तावत् सद्यः तु कौमुदीग्रन्थानुसारमेव तत्र प्रत्युदाहरणं पठितं दक्षिणाः गाथकाः, तत्र दक्षिणाः इत्यस्य निपुणाः अथवा कुशलाः इत्येव अर्थं पुरस्कृत्य इदं प्रत्युदाहरणं सम्भवति इति समन्वयनं प्रकृते कर्तव्यं, तावदेव। अतः तत्र सूत्रे यदि व्यवस्थायामिति नोच्येत तर्हि प्रकृते दक्षिणाः गाथकाः इत्यत्र व्यवस्थायाः अभावे सत्यपि अन्यथा विकल्पेन सर्वनामसंज्ञा स्यात् इति। एवं किल? अनिष्टं रूपं दक्षिणे गाथकाः इत्यपि स्यात्, परन्तु प्रकृतिरूपं दक्षिणाः गाथकाः इत्येव अपेक्षितम् इति उच्यते। अर्थात् सर्वनामसंज्ञा या वर्तते तस्याः सर्वनामसंज्ञायाः अत्र प्रवृत्तिरेव न भवति इति, न विकल्पेन न च कथञ्चिदपि। कुतः? प्रकृते व्यवस्थायाः अभावो वर्तते इति एतदर्थम्। सम्यक् अग्रे कथयति। असंज्ञायां किमिति? संज्ञोपसर्जनीभूतास्तु न सर्वादयः इति वक्ष्यमाणतया संज्ञायां सर्वनामत्वस्य अप्रसक्तेरिति प्रश्नः इति। नाम असंज्ञायाम् इति कुतः उक्तं? वा न वा? तत्र अग्रे एकं वार्तिकं पठिष्यते। किं? संज्ञोपसर्जनीभूतास्तु न सर्वादयः इति। नाम संज्ञाशब्दाः यदि एते सर्वादिगणे पठिताः शब्दाः सम्पद्यन्ते क्वचित्, नाम सर्वादिगणे ये शब्दाः पठिताः ते एव शब्दाः यदि संज्ञाशब्दत्वेन व्यवह्रियेरन्, यथा कश्चन जनः तस्य नाम एव किं सर्व नाम अर्थात् संज्ञा, तस्य संज्ञा एव सर्व इत्यस्ति इति चिन्तयन्तु। एवं किल? तर्हि तत्र तादृशनामत्वेन, नाम एतेषां शब्दानां नामत्वेन यदि प्रयोगः क्रियमाणः भवति तदा तु एतेषां सर्वनामसंज्ञा न भवति। सम्यक्। तर्हि तत्र सः नियमः उच्यते एतया परिभाषया, अग्रे पठिष्यते। का? संज्ञोपसर्जनीभूतास्तु न सर्वादयः। नाम संज्ञाभूतः यः शब्दः, उपसर्जनीभूतश्च यः शब्दः वर्तते, ते तु सर्वादयः न भवन्ति। सर्वादिगणे एव तेषाम् अन्तर्भावः नैव क्रियते इत्युच्यते। एवं खलु? तथा चेत् तत्र संज्ञा गम्यमाना यदि अस्ति तर्हि संज्ञोपसर्जनीभूतास्तु न सर्वादयः इत्यनेन वार्तिकेन एव तेषां सर्वनामसंज्ञायाः निषेधः भवेत् खलु? वा न वा? तर्हि असंज्ञायाम् इति वक्तव्यस्य का अपेक्षा इत्युच्यते खलु? तत्र प्रत्युदाहरिते उत्तराः कुरवः इति। कथयति कुरुशब्दः देशविशेषे नित्यं बहुवचनान्तः इत्युच्यते। नाम देशविशेषार्थे कुरुशब्दः नित्यबहुवचनान्तः प्रयुज्यते इति। अग्रे कथयति सुमेरुम् अवधीकृत्य
तत्र उत्तरशब्दः वर्तते इति अस्ति इह व्यवस्था। खलु उत्तराः कुरवः इति चेत् कस्मात् इति चेत् सुमेरुपर्वतात्, अतः तत्र अवधिः वर्तते। सुमेरुम् अवधीकृत्य तत्र उत्तरशब्दः वर्तते इति अस्ति इह व्यवस्था। नाम अत्र व्यवस्था गम्यमाना अस्ति। यदि वयम् एवं कथयामः, किम् उत्तराः कुरवः कथयति, किन्तु संज्ञाशब्दत्वान् नास्य सर्वनामता। परन्तु संज्ञाशब्दः एषः वर्तते। कः? कुरवः। तस्य च विशेषणम् इदं किम्? उत्तराः। अतः संज्ञाशब्दत्वात् एवं किल, न अस्य सर्वनामता। नाम अस्य सर्वनामता न भवति। यतोहि असंज्ञायां गम्यमानायामेव सर्वनामता उच्यते। संज्ञायां गम्यमानायां तु सर्वनामता नैव उच्यते इति तत्र कथ्यते। एवं खलु। अग्रे किं कथयति? पूर्वादिशब्दानां तु दिक्षु अनादिसङ्केतः इति न तेषाम् इति न ते संज्ञाशब्दाः इति। नाम पूर्वादयः शब्दाः अपि तर्हि तत्र सर्वनामसंज्ञां भजेरन् खलु, तेषामपि सर्वनामसंज्ञा स्यात् खलु इति चेत् तत्रैव इदम् उच्यमानं वर्तते। किं नाम पूर्वादिशब्दानां तु दिक्षु, दिक्कालेषु इत्यपि अत्र पाठः दृश्यते क्वचित्। दिक्षु अनादिसङ्केतः, नाम तेषाम् एतादृश अर्थेषु अनादिकालादारभ्य उपयोगः अथवा प्रयोगः क्रियमाणः वर्तते। इति न तेषां संज्ञाशब्दः इति न तेषां किं कथयति, इति न ते संज्ञाशब्दाः, नाम ते संज्ञाशब्दाः न भवन्ति इति। सम्यक्। ततः कुरुषु तु उत्तरशब्दस्य आधुनिकसङ्केतः इति खलु। कुरुषु तु उत्तरशब्दस्य आधुनिकसङ्केतः इति न ते संज्ञाशब्दाः, नाम संज्ञाशब्दाः ते न भवन्ति इति। नाम असंज्ञाशब्दाः एव ते भवन्ति। नाम कुरूणां कथनाय अथवा कुरुराष्ट्रस्य कथनाय तत्र उत्तरशब्दस्य तु आधुनिकसङ्केतः, नाम आधुनिकः प्रयोगः एषः, न तु प्राचीनः इति कृत्वा तदेव उक्तं खलु। कुरुषु तु शब्दस्य आधुनिकसङ्केत इति। उत्तरशब्दः आधुनिकसङ्केतः इति भवति अयं संज्ञाशब्दः इति मन्यते। नाम अयमपि संज्ञाशब्दः भवति इति तत्र अङ्गीकुर्वन्ति इति मन्यते। अतः तत्र नाम एतावान् यः विचारः कृतः तेन किं ज्ञायते इति चेत्, संज्ञा यत्र न भवति, असंज्ञायां गम्यमानायामेव तत्र व्यवस्थायाञ्च सत्यां जसि परतः विकल्पेन सर्वनामसंज्ञा वक्तव्या इत्युच्यते। परन्तु यदि तत्र संज्ञा गम्यमाना भवति तदा तु सर्वनामसंज्ञा न भवति इत्येव उद्देश्यं तत्र असंज्ञायाम् इत्यस्य वचनस्य कथनस्य भवति। अत एव च प्रकृते रूपद्वयं न भवति। तत्र उत्तराः कुरवः इत्येव उच्यते, न तु उत्तरे कुरवाः इति तु न उच्यते। उत्तरे कुरवाः इति न उच्यन्ते, उत्तरे कुरवः इति न उच्यन्ते, उत्तराः कुरवः इत्येव उच्यते। यतः तत्र जसि परतः सर्वनामसंज्ञायाः प्राप्तिः नास्ति, विकल्पप्राप्तिः नास्ति। सम्यक् इति एतावदुक्त्वा अग्रेपि किमपि उच्यमानम् अस्ति व्याख्यात्रा।
केचित्तु असंज्ञायाम् इत्यभावे, एवं खलु, संज्ञायामेव पूर्वादिशब्दानाम् अप्राप्तविभाषा स्यादित्याहुः इति। नाम केचन अत्र एतां परिभाषाम् अप्राप्तविभाषां कथयति, प्राप्ताप्राप्तविभाषा एषा नास्ति इति प्रतिपादयन्ति। किमुच्यते? केचित्तु असंज्ञायाम् इत्यभावे, संज्ञायाम् इत्यस्य अभावे, संज्ञायाम् एव, नाम संज्ञायां गम्यमानायाम् एव पूर्वादिशब्दानाम् अप्राप्तविभाषा, नाम पूर्वादिशब्दानां सर्वनामसंज्ञानं प्राप्ता आसीत्, अतः एषा अप्राप्तविभाषा अत्र आरब्धा इति आहुः, नाम इति कथयन्ति। एवं खलु। ततः तत्र अग्रे अग्रे यद्यपि सूत्रान्तरम् आरप्स्यते, परन्तु ततः पूर्वम् एतानि यानि अस्माभिः प्रत्युदाहरणानि अत्र श्रुतानि ज्ञातानि, तेषाम् उदाहरणानाम् अर्थः अपि च तेषाम् उदाहरणेषु अर्थं दृष्ट्वा प्रयोगः, अर्थञ्च दृष्ट्वा प्रयोगसङ्गतिः अस्माभिः नूनमेव भवति तत्र ज्ञातव्या। समीचीनं भवतु इति कश्चन विशेषः। पूर्वापरदक्षिणोत्तरापराधराणि व्यवस्थायां संज्ञायाम् इत्यस्मिन् सूत्रे। इदानीमग्रे अत्र अग्रिमं सूत्रम् आरभ्यते। तच्च सूत्रं भवति एवम्। अपि च पूर्वम् एका परिभाषा आगता खलु, संज्ञोपसर्जनीभूतात्मनः सर्वादयः इति। तस्याः विशेषः अथवा तद् परिभाषागतः यः विशेषः, तस्याः विशेषः अस्माभिः अग्रिमपाठे पठिष्यते। एवं खलु? आम्, भवतु। तर्हि अग्रे सूत्रं वर्तते किं? स्वमज्ञातिधनाख्यायाम् इति। तत्र सूत्रे पदपरिचयं प्राप्नुमः। कति पदानि अस्मिन् सूत्रे वर्तन्ते? सूत्रे प्रथमं पदं वर्तते स्वम्। तदनन्तरं द्वितीयं पदं सूत्रे वर्तते अज्ञातिधनाख्यायाम् इति। स्वम् इति सूत्रे प्रथमाविभक्तेः एकवचनान्तं भवति। स्व, तस्य स्थाने तस्य अकारस्य उपरि अनुस्वारः तत्र भवति, स्वम् अथवा मकारः, स्वम् इति। ततः च अज्ञातिधनाख्यायाम्, एवं किल? स्वम् इति उक्तमेव खलु, प्रथमविभक्तेः एकवचनम्। अज्ञातिधनाख्यायाम् इति सप्तमीविभक्तेः एकवचनान्तं रूपं भवति। कथं विग्रहः? ज्ञातिश्च धनञ्च, ज्ञातिधने, ज्ञातिधनयोः आख्या ज्ञातिधनाख्या इत्युच्यते। न ज्ञातिधनाख्या अज्ञातिधनाख्या, तस्याम् अज्ञातिधनाख्यायाम् इत्येवम् अत्र विग्रहः वक्तव्यः। सप्तमी विभक्तेः बहुवचनान्तम् इदं रूपं भवति, एवं किल? प्रकृते अपि तदेव षष्ठी तत्पुरुषगर्भ नै तत्पुरुषसमासो भवति प्रकृते, एवं किल? यतः तदेव ज्ञाति अपि च धनाख्या, नैव, सत्यं, ज्ञाति धनाख्या,
तत्र ज्ञातिश्च धनं च ज्ञातिधनं ज्ञातिधनयोः आख्या जातिधनाख्या इति खलु उक्तं। सत्यं सत्यं। नाम जातिश्च धनश्च इति आदौ जातिधने इति खलु निर्मीयते। तत्र इतरेतरयोगद्वन्द्वः। तदनन्तरं तत्र षष्ठी तत्पुरुषः कथं ज्ञातिधनयोः आख्या ज्ञातिधनाख्या इति। तदनन्तरं नहि तत्पुरुषः न ज्ञातिधनाख्या अज्ञातिधनाख्या एवं रीत्या तत्र उदाहरणानि चिन्तनीयानि। समीचीनम्। ततः तत्र किं किम् अनुवर्तते इति द्रष्टव्यं। प्रकृतसूत्रं प्रति सर्वादीनि सर्वनामानि इत्यस्मात् सूत्रात् सर्वनामानि इत्यनुवर्तते। अपि च विभाषा जसि इति समग्रमपि सूत्रमत्र अनुवर्तते। किं कथयति व्याख्याता तद्द्रष्टव्यम्। कथयति अत्रापि सर्वनामानि इति विभाषा जसि इति च अनुवर्तते। नाम अत्रापि अपि शब्देन किं ज्ञातव्यम्? अपि शब्देन इदं ज्ञातव्यं यत् गते सूत्रे अपि नाम गते सूत्रे यथा तथा अत्रापि इति। एवं खलु? तर्हि प्रकृते तदेव सर्वादीनि सर्वनामानि इत्यस्मात् सर्वनामानि विभाषा जसि इति अनुवर्तते। अग्रे कथयति विग्रहं कृत्वा प्रस्तौति यच्च अस्माभिः पूर्वमेव कृतः यः विग्रहः तत्र कथयति ज्ञातिधनं च ज्ञातिधने तयोः आख्या ज्ञातिधनाख्या इत्युच्यते। न ज्ञातिधनाख्या अज्ञातिधनाख्या तस्मात्। अयं विग्रहः अस्माभिः पूर्वं कृतः एव अस्ति, अतः पुनः सूक्ष्मतया अत्र विचारणीयमिति नास्ति। तस्याम् अज्ञातिधनाख्या तस्यां ततः कथयति अज्ञातिधनाख्यायाम् इति। ततः अग्रे कथयति किं पश्यन्तु। स्वमिति शब्दस्वरूपापेक्षया नपुंसकत्वम् इति। एवं खलु? स्वम् इति शब्दस्वरूपापेक्षा नाम शब्दस्वरूपम् इत्यस्य विशेषणम् अत्र स्वम् इति प्रयुज्यते वस्तुतः। एवं किल? शब्दस्य स्वरूपं शब्दस्वरूपं तत् शब्दस्वरूपापेक्षा नाम विशेष्यत्वेन शब्दस्वरूपम् अत्र प्रयुज्यमानं वर्तते। तन्नपुंसकलिङ्गे तस्य नाम तस्य अत्र अपेक्षा वर्तते। अतः तादृश अर्थापेक्षया स्वम् इति नपुंसकलिङ्गे एव व्यवह्रियते इत्युच्यते। नाम नपुंसकलिङ्गे एव अस्यापि अत्र पाठः सूत्रकारेण कृतः वर्तते। स्वं रूपं शब्दस्य शब्दसंज्ञा इत्यत्र। अग्रे तत्र उच्यते तदाह ज्ञातिधनान्येति स्वे स्वा इति। तत्र सूत्रार्थः क्रियमाणः अस्ति मूले। किं कथयति पश्यन्तु। ज्ञातिधनान्यवाचिनः शब्दस्य नाम तादृशः शब्दः यः ज्ञातिवाचकः नास्ति अपि च धनवाचकः नास्ति तादृशशब्दात् भिन्नस्य ज्ञातिधनान्यवाचिनः स्वरादयश्च या प्राप्ता संज्ञा क्षन्तव्यः स्वशब्दस्य या प्राप्ता संज्ञा स्वराद इति मया अनिष्टं पठितं। स्वशब्दस्य या प्राप्ता संज्ञा नाम का संज्ञा प्राप्ता भवति? सर्वनामसंज्ञा। सा जसि वा स्यात् जसि तस्या सा संज्ञा विकल्पेन भवति इत्यर्थः। सम्यक् इति एतावानेव विचारः अद्यतनपाठे भवतु। अग्रिमं विचारम् आदाय अग्रे वयं पठिष्यामः अग्रिमं च सूत्रं स्वीकृत्य। एतावता अस्य तत्र अजन्तपुल्लिङ्गाधिकारप्रकरणस्य अस्य पाठस्य
षट्त्रिंशस्य पाठस्य अत्रैव अस्माभिः उपसंहरणं क्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः।